ായണാഖില ഗുരു നമസ്തേ നാരായണീയം ദശകം എട്ട് ലക്ഷ്മി സ്വയംവരവും അമൃത ഉത്പത്തിയും തരളാനലം ജലതേരു ജലധേരുതിജകാല കാലകൂടം അമരസ്തുതിവാദമോദനിഘ്നോ गिरिशस्तन्निबभौभवत्प्रियात्तम् विमदत्सुसुरा सुरेषु जाता सुरभिस्ताम् ऋषिशून्यताशिदामन् हयरत्नमबू ददेवरत्नम् विदरुच्चाप्सरसुरेषु तानि जगदीश भवत्परा ता कमनीया कमला बभूव देवी अमुलामवोक्ययाम् विलोलः सकलो वि स्पृहयाम्बभूवलोकः त्वयि दत्त हृदे तदेव देव्यै श्रुदशेन्द्रो मणिपीडिगाम्बेदारीद् सकलोपः कृदापिषेचनीयैः ऋषयस्ताम् सुदिगिर्भिरभ्यषिञ्चन् अभिषेकजलानुपादिमुक्तः त्वदपा गैरव भूषिताङ्गवल्लीम् मणिकुण्डलपीतचेलकार प्रमुखैस्ताममरादयोऽन्वभूषन् वरणः स जमात सा कुजकुम्भ मन्धयाना पद त्वाम् कलिदव्रिन मास साध गिरिशद्रुहिणादि सर्वदेवान् गुणबाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता तुय्यमयापि दिव्यमाला पुरसा तरसा ममानिदयिनाम् भुवनादाम् जननीमनन्यभावाम् त्वदुरोविल सत्त दीक्षणश्री परिवृष्ट्या परिपुष्टमास विश्वम् अधिमोहन बिभ्रमा तदानीम् मदयन्दी गरु वारुणी निरागद पदवी मदास्त्वमेनाम् अधिसम्माननया महासुरेभ्यः तरुणाम्बुध सुन्दरस्तदा त्वम् ननु धन्वन्दरि तुम्बुराशेहे अमृतम् कलशे वहङ्कराभ्याम् अखिलात्तिम् हर मारुतालयेश नारायणा अखिलगुरो गुरो भगवन् नमस्ते हरे कृष्णा गुरुवायरप्पा, नारायण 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 सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा, गोविन्दा...